वेलकम टू ईपीजी पाठशाला। ईपीजी पाठशाला कृते सर्वेभ्यः सर्वाभ्यश्च स्वागतं सुस्वागतं व्याहरामि। इदं प्रथमं पत्रं विषय भवति लघुशब्देन्दुशेखरस्य संज्ञाप्रकरणम्। अद्य पाठ्यविषय भवति पाणिनि व्याकरणस्य वेदांगत्वम्। अत्र मुख्यांशाः भवन्ति पाणिनि व्याकरणस्य वेदांगत्वे प्रमाणम्, अनुबन्धानां सादित्वम्, अनुबन्धानां महेश्वरकृतत्वे भाष्यविरोधः इति शङ्का, अत्र समाधानं वर्णानाम् आदित्वम् इति। भवन्तः जानन्ति वेदस्य षडङ्गानि सन्ति: शिक्षा, कल्प, छंद, नियोक्तं, ज्योतिष, व्याकरणम्। तत्र षड्सु अंगेषु व्याकरणं भवति मुख्यं। मुखं व्याकरणं श्रुतम् इति वचनात् व्याकरणस्य मुख्यत्वं समायाति। पतञ्जलिना अपि महाभाष्यस्य पस्पशान्निके उक्तं यत् ब्राह्मणेन निष्कारणधर्मः षडङ्गो वेदो अध्येयं ज्ञेयश्च इति। अतएव षडङ्गेषु व्याकरणं मुख्यं भवति। तर्हि पाणिनि व्याकरणस्य वेदांगत्वम् अस्ति न वा इति विचारः अधुना प्रचलति। पाणिनिना अष्टाध्यायीग्रन्थः विरचितः। सूत्रात्मको अयं ग्रन्थः। अत्र ग्रन्थे प्रायः 4,000 सूत्राणि सन्ति। आदौ 14 सूत्राणि पाणिनिना पठितानि। एतेषां सूत्राणां कर्ता कः इत्यस्मिन् विषये विवादः परिलक्ष्यते। केषाञ्चित् मतेन एषां 14 सूत्राणां कर्ता पाणिनिः, अन्येषां मतेन महेश्वरः। युधिष्ठिरमीमांसकः तस्य व्याकरणशास्त्र का इतिहास इति ग्रंथे महेश्वरः न भवति 14 सूत्राणां कर्ता पाणिनिरेव एव येषां सूत्राणां कर्ता इति सः प्रतिपादयति। परन्तु नागेशेन लघुशब्देन्दुशेखरे महता प्रयत्नेन संसाधितं प्रमाणितं यत् एतेषां 14 सूत्राणां कर्ता महेश्वरः इति। अतएव 14 सूत्राणां कर्ता महेश्वरः इति नागेशस्य मतम्। येषां 14 सूत्राणां अक्षरसमाम्नायपदेन आम्नायपदेन वा व्यवहारो दृश्यते। बहुषु स्थलेषु महाभाष्यकारेणापि उक्तं वर्णसमाम्नायः इति, अक्षरसमाम्नायः इति। प्रौढमनोरमादिषु ग्रन्थेषु अपि सर्वेषु स्थलेषु 14 सूत्राणां कृते अक्षरसमाम्नाय इति पदस्य व्यवहारो दरीदृश्यते। परन्तु श्रुतिः स्त्रीवेदः आम्नायः इति अमरकोशात् अनुमीयते यत् वेदे एव आम्नाय शब्दस्य प्रयोगः भवति, नान्यत्र। आम्नायस्य क्रियार्थत्वात् अनर्थक्यम् अतदर्थनाम् इति जैमिनीयसूत्रम् अपि अत्रार्थे प्रमाणम्। अर्थात् वेदे एव आम्नाय शब्दस्य प्रयोगः साधुः,
वेदे एव समामनाय शब्दस्य प्रयोगः साधु इति सर्वेषां मतं कोशकाराणाम् अपि मतं वर्तते। अतः प्रत्याहारार्थः प्रणीतेषु अयूण इत्यादि 14 सूत्रेषु आम्नाय समाम्नायः इति प्रयोगः कथं प्रचलति इति अस्माकं समेषां मनसि जिज्ञासा उदेति। अस्याः जिज्ञासायाः प्रशमनाय सिद्धान्तकौमुद्यां लिखितः प्रतिपादयति यत् इति माहेश्वराणि सूत्राणि। सिद्धान्तकौमुद्यां 14 सूत्राणाम् अन्ते इति माहेश्वराणि सूत्राणि इति लिखितम् अस्ति। अर्थात् 14 सूत्राणि महेश्वरात् आगतानि इति अर्थः। ततः आगतः इति सूत्रेण महेश्वर शब्दात् अण् प्रत्यये माहेश्वर भवति, तत्र भवति माहेश्वराणि सूत्राणि इति। अर्थात् 14 सूत्राणि महेश्वरात् आगतानि इति अर्थः समागच्छति। किन्तु बहुषु सिद्धान्तकौमुदी ग्रन्थेषु मातृकादिषु अपि इति पाणिनिसूत्राणि इति लिखितम् अस्ति। अतएव सर्वत्र विवादः परिलक्ष्यते येषां कर्ता कः इति। अतएव येषां कर्ता महेश्वर एव नान्यः इति प्रमाणीकर्तुं नागेशः यतते। महेश्वरस्य भगवतः पाणिनिः महेश्वरात् प्रसादरूपेण एतानि सूत्राणि लब्धवान्। एवं च येषां श्रुतिरूपत्वेन आम्नाय समाम्नाय शब्देन व्यवहारः समीचीनः इति नागेशः प्रतिपादयति। श्रुतिमूलकत्वात् येषां वेदांगत्वम् आनुपूर्विमूलिका श्रुतिरेव इति तैः उक्तम्। अतः श्रुतिमूलकत्वात् अस्यैव वेदांगत्वम् इति नागेशेन प्रोक्तम्। अत्र एव शब्दः नागेशेन प्रयुक्तः। यदि अस्यैव वेदांगत्वम्, अस्यैव नाम पाणिनि व्याकरणस्य एव वेदांगत्वं, तर्हि पाणिनि प्रणीत व्याकरणात् पूर्वं व्याकरणस्य वेदांगत्वं किं नास्ति इति प्रश्नः समागच्छति। अत्र एव शब्दः अप्यर्थकः। भगवतः पाणिनेः सूत्राणां प्रायेण प्रत्याहारद्वारा प्रयोगसाधुत्वविधानेन प्रत्याहारस्य च वर्णसमाम्नाय मूलकत्वेन पाणिनीय व्याकरणस्य श्रुतिमूलकत्वं सूचितं नास्ति तत्र किन्तु पाणिनेः पूर्वं यानि व्याकरणानि आसन् येषामपि वेदांगत्वम् आसीत्। अतएव अत्र एवकारः अप्यर्थकः इति, अर्थात् श्रुतिमूलकत्वात् अस्यापि वेदांगत्वम्। अस्यापि नाम पाणिनि व्याकरणस्यापि वेदांगत्वम् इति अर्थः। अतएव पूर्वम् अपि व्याकरणस्य वेदांगत्वं सुरक्षितम्। पाणिनीय व्याकरणस्य वेदांगत्वे किं प्रमाणम् इत्यस्मिन् विषये विचारः प्रस्तूयते। श्रुतिमूलकत्वात् पाणिनीय व्याकरणस्य वेदांगत्वम् अस्ति इति नागेशस्य मतम्। अत्रार्थे पाणिनीय शिक्षावचनम् एव प्रमाणम्
पाणिनीयशिक्षायाम् उक्तमस्ति यत् येनाक्षरसमाम्नायम् अधिगम्य महेश्वरात् कृत्स्नं व्याकरणं प्रोक्तं तस्मै पाणिनये नमः इति। येन भगवता पाणिनिना महेश्वरात् वर्णसमाम्नायम् अधिगम्य नाम संप्राप्य कृत्स्नं नाम समग्रं व्याकरणं प्रोक्तं तस्मै पाणिनये नमः इति अर्थः। अनेन सूचितं यत् महेश्वरात् लब्धा यं श्रुतिः वर्णसमाम्नायस्य श्रुतित्वातेव सोऽयम् अक्षरसमाम्नायः पुष्पितः फलितश्च चंद्रतारकवत् प्रतिमंडितो ब्रह्मराशिः इति भाष्यवचनं संगच्छते। भगवता पतंजलिना महाभाष्ये एतद् वाक्यमुक्तं सः अयम् अक्षरसमाम्नायः पुष्पितः फलितः चंद्रतारकवत् प्रतिमंडितः ब्रह्मराशिः अक्षरसमूहः वर्णसमूहः इति। अत्रापि भाष्यकारेण पतंजलिना अक्षरसमाम्नाय शब्दस्य प्रयोगः कृतः। अयमित्यादि श्रुतिरूप वर्णसमाम्नायः पुष्पितः फलितः नाम सुशोभितः ब्रह्मराशिः नाम वेदसमूहः इति समाम्नाय शब्द व्यवहारः सर्वथा उपपद्यते। येषां चतुर्दश सूत्राणां वेदत्वे नास्ति कश्चन संदेहः। भर्तृहरिणापि प्रोक्तं यत् यथा एव इदम् अव्युच्छिन्नं चंद्रतारकादिः एवं अस्य अक्षरसमाम्नायस्य न कश्चिदाधुनिकः कर्तास्ति एवमेव वेदपारम्पर्येण स्मर्यमाणः इति। भर्तृहरिणा चतुर्दश सूत्राणां कृते अक्षरसमाम्नाय शब्दस्य प्रयोगः कृतः। एवं च अस्य न कश्चन आधुनिकः कर्ता अस्ति इति तेन उक्तम्। अर्थात् येन रूपेण इदम् अव्युच्छिन्नं नाम शरीरकर्तृकत्वेन अपरिच्छिन्नम् अर्थात् अनस्वरं कथं चंद्रतारकादिवत् यथा चंद्रस्य तारकाणां स्थितिः तथैव अनस्वरम् अस्य अक्षरसमाम्नायस्य न कश्चित् आधुनिकः शरीरी कर्ता अथवा रचयिता अस्ति इति भर्तृहरेः मतं। वेदसम्बन्धि यत् पारम्पर्यं तेन स्मर्यमाणः वर्णसमाम्नायः वेदस्य ये वक्तारः श्रोतारश्च तैः अध्याप्यमानत्वात् अधीयमानत्वाच्च अस्यापि वेदत्वं सूचितं। वर्णसमाम्नाय मूलक व्याकरण शास्त्रद्वारेण पुष्पितत्वं शब्द प्रयोगेण इदं शास्त्रं फलितत्वम्। उपर्युक्तेषु प्रमाणैः चतुर्दश सूत्रेषु समाम्नाय शब्द प्रयोगेण वेदत्वं माहेश्वरत्वं च स्फुटम् उपपन्नम्। येषां सूत्राणां वेदत्वातेव
तन्मूलकस्य पाणिनीयव्याकरणस्य वेदांगत्वमपि संगच्छते। अनुबंधानां सादित्वम् अनादित्वं वा विचारः प्रस्तूयते। अनुबंधानां कर्ता महेश्वरः। अनुबंधाः इत्संज्ञायोग्याः। चतुर्दश सूत्रेषु अन्त्याः वर्णाः इत्संज्ञकाः। मतान्तरे लणसूत्रस्थस्य अकारश्च इत्संज्ञकः। अनुबंधाः महेश्वरकृता एव इति लघुशब्देन्दुशेखरे नागेशेन प्रतिपादितम् अस्ति। अर्थात अनुबंधानां सादित्वं सुपपादम्। चतुर्दश सूत्र व्याख्यायां नंदिकेश्वरकृतकाशिकायां अनुबंधानां महेश्वरकर्तृकत्वं स्पष्टतया प्रोक्तम्। तथा हि नृतावसाने नटराजराजः ननादढक्कां नवपञ्चवारम् उद्धर्तुकामः सनकादिसिद्धान् एतद्विमर्शे शिवसूत्रजालम्। महर्षि पाणिनिः व्याकरणशास्त्ररचना उपायं समधिगन्तुं सनकादयः ब्रह्मज्ञानं लब्धुं महेश्वरं तपसा आराधितवन्तः। तपसा भगवान् आशुतोषः सन्तुष्टः सञ्जातः। अतः सनकादिसिद्धान् उद्धर्तुकामः नटराजराजः शिवः नृतावसाने चतुर्दशवारं ढक्कां नादयामास। यदा नटराजराजः शिवः ताण्डवनृत्यस्य अवसाने ढक्कां ननाद अर्थात नादयामास अंतर्भावितः। कतिवारं? चतुर्दशवारम्। एतत् ढक्का निनाद उद्भूतं शिवसूत्रजालं महेश्वर प्रसादलब्धं वर्णात्मकसूत्रसमूहं विमर्शे नाम अहं नंदिकेश्वर विचारयामि इति अर्थः। अत्र विमर्शे इति पदं प्रदत्तं। यद्यपि मृषधातुः परस्मैपदी वर्तते, विमृशामि इति प्रयोगः युक्तः। अहं विमृशामि, अहं नंदिकेश्वरः विमृशामि विचारयामि इति अर्थः स्यात्। तथापि अत्र आर्षप्रयोगात् आत्मनेपदं विहितम्। आत्मनेपदे विमर्शे इति प्रयोगः भवति। अयं तु आर्षप्रयोगः। अथवा विमर्शे इति न क्रियापदं परन्तु सप्तम्यन्तं पदं। विमर्श शब्दस्य सप्तमी विभक्तौ एकवचने विमर्शे इति रूपं भवति। विमर्शे सति इत्यर्थः। अर्थात विचारे सति शिवसूत्रजालं बभूव इति अर्थः करणीयः। प्रत्येकं नादात् अयोन इति एकैकं सूत्रम् अभिव्यक्तम्। एभिः सूत्रैः पाणिनिना अष्टाध्यायी विरचिता। सनकादयश्च ब्रह्मज्ञानम् अवापुः। अनुबन्धानां सादित्वे अपरं प्रमाणं भवति। यथा
तत्र सर्वत्र सूत्रेषु अन्त्यवर्ण चतुर्दशम धात्वर्थम समुपादिष्टम पाणिन्यादि इष्ट सिद्धये। अत्र श्लोके धात्वर्थम इति पदस्य अर्थद्वयं वर्तते। तत्र प्रथमो अर्थः धातु मूलक शब्द शस्त्र प्रवृत्त्यर्थम इति, द्वितीयो अर्थस्तु क्रियावाचक पद संपत्त्यर्थम इति। तथा च माहेश्वर सूत्रेषु णादिलान्तम अन्त्यम वर्ण चतुर्दशम अर्थात अयूण इत्यत्र णकारः वर्तते, अन्तिमं सूत्रम हल तत्र लकारः वर्तते। अतएव णादिलान्तम अन्त्यम वर्ण चतुर्दशम पाणिनि सनक प्रभृतीनां सिद्धानां इष्ट सिद्धये धात्वर्थम समुपादिष्टम समुचितम प्रकल्पितम इति अर्थः। अनुबंधकरणार्थश्च वर्णानाम उपदेशः इति पतंजलिना उक्तम्। वर्णानाम उपदेशः किमर्थः इति प्रश्नस्य समाधानार्थं भगवता पतंजलिना पस्पशान्निके उक्तम् अनुबंधकरणार्थश्च वर्णानाम उपदेशः। इदं भाष्यवचनम् अत्रार्थे विनिगमकम्। अत्र भाष्ये करणशब्द प्रयोगेण येषाम् अनुबन्धानां सादित्वं सूचितं। यतो हि अनादिषु करणशब्दस्य प्रयोगः न कुत्रापि दृश्यते। अनुबन्धानां कृतत्वं च उपदेशकर्तृकर्तृत्वमेव। उपदेशस्य कर्ता महेश्वरः, स कर्ता निर्माता यस्य तत् महेश्वरकर्तृकमेव। अनुबन्धानां सादित्वे वृत्ति समवायार्थो वर्णानाम् उपदेशः कर्तव्यः इति भाष्यम् अपि प्रमाणम्। पाणिनेः लाघवेन शास्त्रप्रवृत्तिफलको यः समवायः वर्णानां क्रमेण सन्निवेशः तदर्थ वर्णानाम् उपदेशः करणीयः इति भाष्यार्थः। अर्थात लाघवेन शास्त्रप्रवृत्त्यर्थं वर्णानां क्रमेण सन्निवेशः कृतः इति आशय। अणादि प्रत्याहार द्वारा पाणिनि शास्त्र प्रवेशाय वर्णानां क्रमेण उपदेशः आवश्यकः। अर्थात अणादि संज्ञाभिः लघुना उपायेन इको यणचि इत्यादीनां प्रवृत्तिः संभवति। एवं च अयम् उपदेशः पाणिनेः अन्यकृतः इति सूच्यते। अनेन प्रकारेण माहेश्वरसूत्रेषु अन्त्याः चतुर्दशवर्णाः महेश्वरकृताः। अतः अनुबन्धाः सादयः इति निश्चीयते। येषाम् अनुबन्धानां सादित्वेपि चतुर्दशसूत्रेषु श्रुतित्वम् उपपन्नमेव। ईश्वरचारितः शब्दराशि हि एव श्रुति। चतुर्दशसूत्राणाम् उपदेष्टा न केवलम् ईश्वरः अपितु स्वयं महेश्वरः। अतएव तत्र श्रुतित्वम् उपपन्नम् इति नास्ति संदेहः। यदि येषु चतुर्दशसूत्रेषु श्रुतित्वं न स्वीक्रियेत तदा येषां ब्रह्म उपदेशकत्वं नोपपन्नं स्यात्। यतो हि वचनं वर्तते श्रुतिवाक्येभ्यः वेदवचनेभ्यः
श्रोतव्यः नाम उपदेशो ग्राह्यः इति। अनुबन्धानां महेश्वरकृतत्वम् इति अस्माभिः सिद्धान्तितं बहुभिः प्रमाणैः नागेशेन एतद् संसाधितम् एवं च अनुबन्धाः साधयः इति तैः प्रमाणीकृतम्। यदि अनुबन्धानां महेश्वरकृतत्वम् इति अस्माभिः स्वीकरिष्येत तर्हि भाष्यविरोधः भवति इति शङ्का उदेति। लणसूत्रे भाष्ये णकार विषय आचार्य प्रवृत्तिः ज्ञापयति व्याख्यानतः इति उक्तम्। अस्य अयमाशयो यत् सर्वे अनुबन्धाः सकृत् उपदिष्टाः, परन्तु णकारानुबन्धः वारद्वयम् उपदिष्टः। अयुण् इति सूत्रे णकार अनुबन्धः वर्तते, लणसूत्रेपि णकार अनुबन्धः वर्तते। अतः अत्र संशयो जायते यत् अण् प्रत्याहारः पूर्वेण णकारेण स्यात्, अर्थात् अयु इति त्रयाणां बोधः, अथवा परेण नकारेण अयु रु लु ए ओ अय्यौ ह य ब र ट ल एतेषां वर्णानाम् इति प्रश्नः आगच्छति। इत्थं पाणिनिकर्तृकलणसूत्रघटकणकार विषय संदिग्ध उच्चारणं ज्ञापयति व्याख्यानतो विशेष प्रतिपत्ति नैसन्देहात् अलक्षणम् इति। अनया परिभाषया व्याख्यानात् संदेहस्य दूरीकरणं विधेय। अत्र आचार्यपदेन पाणिनिः गृह्यते। अतः अनुबन्धाः कथं महेश्वरकृता इति शङ्का उदेति। अत्र समाधानम् एवं भवति। वस्तुतः आचार्यप्रवृत्तिः ज्ञापयति इत्यत्र आचार्यपदेन महेश्वर इति गृह्यते। 14 सूत्रानुबन्धाः पाणिनिकृता एव इति वक्तुम् अस्माभिः न शक्यते। अनुबन्धानां महेश्वरकृतत्वे खण्डनम् अनुचितं भवति। यतो हि महेश्वरेण प्रणीताः अनुबन्धाः तेषां खण्डनं न समीचीनं, किन्तु भाष्यकृता पतञ्जलिना अस्य खण्डनं कृतम्। येषां 14 सूत्राणां श्रुतित्वे नियमवर्णनम् इति सूत्रे भाष्यकृता मकारस्य प्रत्याख्यानं कृतं यत् तत् असङ्गतं स्यात्। महाभाष्ये पतञ्जलिना उक्तं यत् अत्र मकारस्य आवश्यकता नास्ति, यतो हि शिष्टाः श्रुतिमण्डनं न आमनन्ति। अतएव कथं श्रुतेः वेदवाक्यस्य समामनायस्य प्रत्याख्यानं पतञ्जलिना कृतम् इति प्रश्नः आगच्छति। अत्र समाधानम् इत्थं भवति। वस्तुतः नियमवर्णनं सूत्रे भाष्यकारेण मकारस्य प्रत्याख्यानं न कृतं। तस्य प्रत्याख्यान परभाष्यं न खण्डनपरं, परन्तु दृष्ट अदृष्टार्थ विचारपरम्। अतः न शिष्टाचार विरुद्धं प्रत्याख्यानमिदम्। अस्य प्रत्याख्यानस्य अयमाशयो यत् मकारोच्चारणं किं
अदृष्टमात्र प्रयोजकम अथवा दृष्टादृष्ट उभय प्रयोजकम इत्येव विचारः पतंजलिना उपस्थापितः इति विचारे भाष्यकारस्य पतंजलेः तात्पर्यं भवति यत्र अदृष्टमात्र प्रयोजनं सिद्ध्यति तत्र प्रत्याख्यान व्यवहारः येषां वर्णानां पदानां वा दृष्ट अदृष्ट प्रयोजन द्वयं वर्तते तेषां प्रत्याख्यानं न कुत्रापि दृश्यते भाष्ये येषां केवलम् अदृष्टम् एव प्रयोजनं तेषामेव प्रत्याख्यानं कृतं पतंजलिना तदुक्तम् इको यणचि सूत्रे भाष्ये सामर्थ्य योगात् नहि किंचित् तत्र पश्यामि शास्त्रे यतनर्थकं स्यात्। सामर्थ्य योगात् इत्यस्य अर्थः किम्? सम्यक् अर्थः समर्थः तस्य भावं सामर्थ्यम्। अत्र अर्थशब्दः प्रयोजनवाची। सामर्थ्यस्य योगः नाम संबंधः तस्मात् सामर्थ्य योगात् अथवा योगस्य नाम सूत्रस्य सामर्थ्यम योगस्य सामर्थ्यम सामर्थ्य योग राजदंतादित्वात् योग शब्दस्य परनिपातः भवति। सामर्थ्य योगात् इत्यस्य अर्थः भवति प्रयोजन सद्भावात् इति। अत्र व्याकरणशास्त्रे यत् अनर्थकं निष्प्रयोजनं स्यात् इति न पश्यामि न जानामि। अर्थात् अत्र व्याकरणशास्त्रे एतादृशं किमपि निष्प्रयोजनं न वर्तते इति पतंजलिना उक्तम्। अर्थात् दृष्ट प्रयोजनस्य अभावेपि अदृष्ट प्रयोजनं वर्तते एव। व्याकरणशास्त्रे किमपि निष्प्रयोजनं नास्ति इति निष्कर्षः। यदि व्याकरणे केषाञ्चित् वर्णानां दृष्टं प्रयोजनं नास्ति इति उच्यते तर्हि वर्णेनापि अनर्थक्येन न भवितव्यम् इति भाष्यवचनेन साकं विरोधः स्यात्। वस्तुतः अत्र भाष्ये अनर्थकत्वं न दृष्ट प्रयोजन शून्यत्वरूपं किंतु बोध्यार्थराहित्य रूपम् एव भवति। एवंच अर्थरहितानि वचनानि यथा लोके तथा अत्रापि इति शंकायाः निरासाय भाष्यकृता एको वर्णः अनर्थको अत्र शास्त्रे नास्ति सूत्रस्य अनर्थक्यम् इति का कथा दूरे तिष्ठतु। अर्थात् कश्चन वर्णः बोध्यार्थरहितः नास्ति इति भाष्यस्य आशयः न तो दृष्ट प्रयोजन शून्यः नास्ति। इत्थम् अनुबन्धः सादयः महेश्वरकृता एवेति सिद्धान्तः। वर्णानाम् आदित्वम् अनुबन्धानां सादित्वम् इति सिद्धान्तः भवति। चतुर्दश सूत्रेषु अनुबन्धातिरिक्तस्य सर्वस्य वर्णस्य अनादित्वं सूचितम् अनुबन्धकरणार्थश्च इति भाष्यात्। तदुक्तं ऋक्तन्त्र व्याकरणे इदम् अक्षरछन्दः वर्णशः समनुक्रान्तं यथा आचार्यः ऊचुः। ब्रह्मा बृहस्पतये प्रोवाच बृहस्पतिरिन्द्राय इंद्रो भरद्वाजाय भरद्वाज ऋषिभ्यः ऋषयः ब्राह्मणेभ्यः न खलु इमम् अक्षर समाम्नायम् इति आचख्यते न भुक्त्वा न नक्तं प्रब्रूयात् ब्रह्मराशिः इति। इदम् अक्षरछन्दः नाम
अक्षराणां बोधकं वेदरूपं वर्णशः वर्णं वर्णं व्याप्य अत्र विप्सायां सस्प्रत्ययः समनुक्रान्तं सम्यक् रूपेण दर्शितं मया इत्यर्थः। ब्रह्म प्रतिपादकः वर्णराशिः भोजनानन्तरं रात्रौ नोच्चारयेत्। ब्रह्म प्रतिपादकत्वातेव अस्य वर्णसमाम्नायस्य ज्ञाने सर्वेषां वेदानां पारायणे पुण्यं फलं प्राप्यते। मंत्रोपदेशवत् वर्णोपदेशः स्वीकरणीयः। उपदिश्यमानाः मंत्राः आद्योच्चारण विषयाः न भवन्ति, किन्तु पूर्वं बहुभिः उच्चरितत्वेन सिद्धाः एव भवन्ति। एवं प्रकारेण पाणिनि व्याकरणस्य वेदांगत्वं प्रतिपादितं संसाधितं प्रमाणीकृतं नागेशेन। 14 सूत्राणि न पाणिनिना विरचितानि, परन्तु महेश्वर प्रसादतया लब्धानि, अतएव माहेश्वराणि इति प्रयुज्यते। पाठ्यांश संग्रह उपस्थाप्यते। महेश्वर कृतत्वात् अनुबन्धाः सादयः वर्णाः अनादयः। श्रुतिमूलकत्वात् पाणिनीय व्याकरणस्य वेदांगत्वम् अक्षुण्णम्। 14 सूत्रेषु समाम्नाय शब्द प्रयोगेण वेदत्वं माहेश्वरत्वं च स्फुटम् उपपद्यते। अनुबन्धकरणार्थश्च वर्णानाम् इति भाष्यवचनेन करणशब्द प्रयोगेण अनुबन्धानां सादित्वं सूचितम्। आचार्य प्रवृत्तिः ज्ञापयति इत्यत्र आचार्यपदेन महेश्वर एव गृह्यते, न तु पाणिनिः। मकार प्रत्याख्यान परभाष्यं न खंडन परम, परंतु दृष्ट दृष्टार्थ विचार परम एवं व्याख्यानं संपन्नम।